जात वसन्तो अस्यासीदाज्यम् ग्रीष्म शरद्रविः सप्तास्यासन् परिदयः त्रिसप्तः समिदः कृताः देवाय यज्ञम् तन्वानाः अबध्नन् पुरुषम् पशुम् तं यज्ञम् बर्हिषि प्रोक्षन् पुरुषम् जातमग्रतः तेन देवाय जन्त साध्या ऋषयश्च ये तस्मात् यज्ञात् सर्वभूतः संवृतम् पृषदाज्यम् पशुगुस्तागुश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्मात् यज्ञात् सर्वभूतः मृजः सामानि जग्विरे छन्दागुंसि जग्विरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त एकेचोभयादकः गावोह जग्विरे